श्री गणेशाय नमः। श्री सत्यनारायण व्रत कथा प्रथमोऽध्यायः। व्यास उवाच एकदा नैमिषारण्ये ऋषयः शौनकादयः पप्रच्छुर्मुनयः सर्वे सूतं पौराणिकं खलु। एकदा नैमिषारण्ये ऋषयः शौनकादयः पप्रच्छुर्मुनयः सर्वे सूतं पौराणिकं खलु। ऋषय ऊचुः व्रतेन तपसा किं वा प्राप्यते वाञ्छितं फलं। तत्सर्वं श्रोतुमिच्छामः कथयस्व महामुने। व्रतेन तपसा किं वा प्राप्यते वाञ्छितं फलं। तत्सर्वं श्रोतुमिच्छामः कथयस्व महामुने।